ओम हिरण्यपात्रं मधो पूर्णं ददाति वदभ्यो सामेति एकदा ब्रह्मणोपहरति एकदैवैतपान आयुस्तेजो ददाति अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसिद्धेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सम्राजं च विराजं चाधिस्त्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य जः मुखे तजामासकं सृजामसि सन्ततस्त्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यस्त्रीरस्तु नित्यमङ्गलानि भवन्तु। ओम ऐं ह्रीं श्रीं श्रीदुर्गा कामेश्वरी ललिता महात्रिपुरसुन्दरी परा भट्टारिका देवी कर्पूरानन्दमङ्गलनीराजनं दर्शयामि नीराजनं समर्पयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि रक्षां धारयामि नमस्करोमि। जय बोलो दुर्गा माता की जय।